प्रोक्ष्या रेवत्सत्त्वा समिधप्रसवे अश्विनौ बाहुभ्याम् अश्विनौ भेषज्येन वेदसे ब्रह्मवर्चसायाभिषिञ्चामि रेवत्सत्त्वा समिधप्रसवे अश्विनौ बाहुभ्याम् इन्द्रस्येन्द्रियेण सिंहै यशसे अफलायाभिषिञ्चामि रेवत्सत्त्वा समिधप्रसवे अश्विनौ बाहुभ्याम् सरस्वती वाचो यन्त्रेणाग्नेत्वा साम्राज्येनाभिषिञ्चामीन्द्रस्य त्वा साम्राज्येन अभिषिञ्चामि बृहस्पतेः त्वा उत्तमर्मि साम्राज्येनाभिषिञ्चामि देवत्सत्त्वाभिविदप्रवेशिनो बाहुभ्यां भूष्णोष्टाभ्यां सरस्वती वाचो यन्त्रेणाग्नेत्वा साम्राज्येन अभिषिञ्चामि भोर्भवस्सुभो भोर्भवस्सुभो भोर्भवस्सुवः। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमहिमं नमः नमस्ते सुधर्मणे बाहुभ्यां हृदये नमः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय नीलकण्ठाय मृत्युञ्जयाय सर्वेशाय सदाशिवाय श्रीमन्महादेवाय सुन्दराय